शुभाभ्यां शुभे शोभनाब्दमूर्ते स्वेदवराकल्पे वैवस्वतमन्वन्तरे कलिके प्रथमोपादे जम्बुद्वीपे भरतवर्षे वरदखण्डे सदाब्धिमीरुहा दक्षिणदिग्भागे कृष्णाकावेर्यो मध्यप्रदेशे अस्मिन् वर्तमानेन व्यवहारिकचान्द्रमानेन प्रभवादि षष्ठीसंवत्सराणां मध्ये श्रीविश्वावसनाम संवत्सरे दक्षिणायने भाद्रपदमासे शुक्लपक्षे तदीयम्यां शुभनक्षत्रा शुभयोगमखलकुजवासयुक्तानां शुभनक्षत्रा शुभयोगशुभकरणेवं गणविषेण विष्ठायां श्रीभगवदाग्नेया भगवत्कैङ्कर्यरूपं साक्षात् श्रीमहागणाधिपति सीतारामलक्ष्मणभयाञ्जनेय समदेवता सनिधोभयाञ्जनेय समदेवताभ्यो नमः। आस्यान् सुगोत्रद्भवस्य कौण्डिन्य सुगोत्रद्भवस्य नाम देश्य बालवेङ्कटशेषतल्पसाय नाम देश्य अन्नपूर्णा नाम देश प्रवीण नाम देश ज्योत्स्ना नाम देश जगदम्बास्तेन सर्वयां दर्दं पुत्रपौत्राब्दर्दं आरोग्यप्राप्यर्थम् आयुष्यां दर्दं वंसां दर्दं साक्षात् श्री महागणाधिपति सीतारामलक्ष्मण अभयाञ्जनेय समदेवता स्निधोभयाञ्जनेय समदेवताभ्यो नमः। अत्यसुगोत्रद्भवस्य रघुनाथ नाम देश जयन्ती नाम देश सह कुटुंबास्तेम सर्पयां दर्दं तद्भात्भागामोक्षावलहिदर्दं सकलकार्यां दर्दं आरोग्यप्राप्यर्थम् आयुष्यां दर्दं वंसावदर्दं साक्षात् श्री महागणाधिपति सीता काश्यप शगोत्रभ्यो शंसी धन्नाम देश स्वाति नाम देश स्वान्वी नाम देश जान्वी नाम देश सविता नाम देश सा कुटुंबास्तेम सर्पयां दर्दं श्रीवत्सगोत्रभ्यो च प्रेम कुमार नाम देश रजनी नाम देश श्रीकीर्ति नाम देश नागलक्ष्मी नाम देश शांतम्मा नाम देश कुटुंबास्तेम सर्पयां दर्दं तद्भात्भागामोक्षावलहिदर्दं सकलकार्यां दर्दं आरोग्यप्राप्यर्थम् आयुष्यां दर्दं प्राणदर्दं साक्षात् महागणाधिपति सीतारामलक्ष्मणभयाञ्जनेय समदेवता सदोभयाञ्जनेय समदेवताभ्यो नमः। अभयाञ्जनेय समदेवताभ्यो नमः। सिन्दूरभिषेकार्थ पूजां चिकरङ्गत्वेन नागफलदलपूजां चिकरङ्गत्वेन पञ्चामृताभिषेकार्थ पूजां चिकर्षे सर्वे जनाः सुखिनो भवन्तु समस्तमङ्गलानि भवन्तु तदास्तु नित्यमङ्गलानि भवन्तु तदास्तु सर्वे जनाः सुखिनो भवन्तु। साक्षात् श्री महागणाधिपतिदेवताभ्यो नमः। वां गणानाहन्त्वा गणपतिं वामहे कविं कवीनामुपमश्रमश्रमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्चिन्वन्नोतिभिश्रेषादनं श्रीमहागणाधिपतिदेवताभ्यो नमः। वां सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनादिभवे भवस्वमान् भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रोपेभ्यः। ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ओं तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात्। ओं नमो भवाय च रुद्राय च नमः सद्भाय च पशुपते च नमो नीलग्रीवाय च शितिकण्ठाय चित्तकेशाय च नमः सहस्राक्षाय च सहधन्वने च नमो गिरिसाय च शिपिविष्टाय च नमो मीरुष्ठमाय चेशमते च नमो रस्पाय च वामनाय च नमो बृहदे च परशीयसे च नमो वृद्धाय च संवृत्तने च नमः क्रियाय च प्रथमाय च नमः समे च जराय च नमः शीक्रियाय च सीभ्याय च नमो वद्भर्याय च कल्याय च नमः सोदस्याय च दीप्ताय च नमो पकरमाणाय शोभिन्दते च नमः आख्यदके च प्रकृतके च नमो वक्रिकेभ्यो देवानागुंसतेभ्यः नमो विशेनकेभ्यो नमो शन्पक्केभ्यः नमः निरतेभ्यो नमः आमिवत्केभ्यः धापेन्द्रसस्पदे दरिद्रं निलोहिता येषां पुरुषाणां येषां पशूनां माभेद्धारोमो येषां किञ्चनामतो यादेरशिवाधनाशिवास्ताहवेळी शिवारुद्रशवेळी तयानां जीवसे तवसेकवर्तिने क्षयद्वैराष्टं नमस्मे ते अस्तु रक्षाचनजदेव ब्रूहि सर्मयश्चद्विपराः स्तुहि स्थितं गर्तहदं जुवानं मृगन्न भीमभद्रमुग्नं राजरित्रे अन्यन्तो अस्मिन्योपन्तु सेनाः परिणोरुद्रस्य एतर्वक्तवरित्वेषधर्मद्रगायोऽवस्थिरामगवभ्यः मेड्वस्तोकायतनयाय मृडयामीडुष्ठमशिवतमः शिवो नः सुमना भवा विध्यन्दनकपद्युना विशल्यो भानभागं बुधा अनेसन्नशेषवावरश्यनिषङ्गदह्याते एतद्मीडुष्टमहस्ते बभूव तेदनः तया अस्मान् विस्पदत्वमयक्मया परिपूजा नमस्त्यास्माय धाय नाददाय दृष्टवेः बाह्भ्यामुतते नमो बाहुभ्यां तव दन्वने परिधे दन्वनो एतिरस्मान् प्रणक्तविस्पदः दोषस्तवारे अस्मिन्निदेहितं सम्भवे नमः। नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओं नमो हिरण्यबाहवे सेनान्येदिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। कृष्णवीधाय दावते सत्त्वनां पतये नमो नमः। वां नमो भवाय च रुद्राय च नमः सद्भाय च पशुपते च नमो नीलग्रीवाय च शितिकण्ठाय च प्तकेशाय च नमः सहस्राक्षाय च सदन्वने च नमो गिरिसाय च शिपिविष्टाय च
नमो मीरुष्ठमाय जेषमते च नमो रस्पाय च वामनाय च नमो बृहते च परशीयसे च नमो वृद्धाय च संवृद्धने च नमग्र्याय च प्रथमाय च नमासवे च जराय च नमः शीघ्र्याय च सेभ्याय च नमो वर्याय च कल्याय च नमः सोदस्याय च दीप्याय च नमो पगरमानाय च विन्दते च नमः किदके च प्रकृतके च नमो वक्रिकेभ्यो देवानागम्प्रदेभ्यः नमो वशीनकेभ्यो नमो शन्त्वक्केभ्यः नमानिरथेभ्यो नमामि वत्केभ्यः ध्यापयन्तसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भेद्भारोमो येषां किञ्चनामतयाथे रुद्रशिवाधनो शिवाविस्पाहवेड्जी शिवारुद्रशवेड्जी तया नो मृतजीवसेः तपसे कवर्तिने क्षेद्वैराष्ट्रं नमस्पेते अस्तु रक्षा च नजितयब्रोहित् सर्मयस्य द्विपराहास्तु हि शतं कर्तहतं युवानं मृगन्न बेहत्तमकं अस्मिन्नेव बन्तु सेनाः परिणोरुद्रस्य एतर्भक्तपरिद्वेषधर्मद्रगायोऽवस्थिरामगवभ्यः मेद्वस्तोकाय धनयाय मृडयामि हृष्टमसिवतमः शिवो नः सुमना भवा विद्यन्तनकवर्तिनो विशल्यो बाणवाकुम्भता अनेसन्नशेषवावरश्यनिशङ्कतिः याते एतन्मीरुष्टमहस्ते बभूव तेदनः तयः अस्मान् विस्पदत्नायक्नया परिपूजा नमस्ते अस्माय धाय अनादताय दृष्टवेः वाप्यामत्ते नमो बाहुभ्यां तव तन्वने परिधेदन्वनो इति रस्मान् पुडक्तु विस्पदः अदो इष्टस्वार्यस्पन्निवेदम् आपोष्ठामयो भुवः स्थानवोर्जिताथनामहेरणाय चक्षसे योवस्यवतमोरथा तस्य वाजेदयनः उस्तेनो मातरः तस्मारङ्गमामभो यत्सख्याय जन्मतापो जनयता च नः